हरी बोल हरी हरी बोल हरी पञ्चदशोऽध्यायः श्री पुरुषोत्तमयोगः श्री भगवानुवाच ऊर्ध्वमूलमनःसाकामश्वतम्प्राहुरव्ययम् छन्दांसि यस्य करमानुबन्धी मनुष्यलोके नरोपमस्मेहतर्गोपलभ्यते कन्तो न चादीन च संप्रतिष्ठान् अशुभार्थमेनं सविरूढमूलामसङ्गशास्त्रेण दृढेन चित्वा ततः पदं दापरिमाविताभ्यं यस्मिन् गतानानि वर्तन्ति भूया तमेव चार्यं पुरुषं प्रपद्ये यतः प्रवृते प्रसुता पुराणे निर्माणमोहाजितसङ्गदोषा अद्यापरित्या विनिवृत्तकामा तं दे विमुक्ता सुखदोखसंज्ञै गच्छन्ति मूढा पदमाम्बयं तद्भाषयते सूर्यो ममैवाङ्गोके जीवभूतसनातनः मनसष्ठानि पश्यन्ति पश्यन्ति ज्ञानचक्षुषा गन्तो योगिनश्चैन पश्यतात्मानमस्थिरम् चक्षो प्राकृतात्मानो हरि बोल हरि हरि बोल हरि हरि बोल तेजो जगत् भासते किल गच्छन्द्रवसिदच्चाग्नौ तत्तेज विद्यमापकम् कामा विश्वज भूतानि नारयाम्यहमोजसा उष्णामि चोषी सर्वा सोम भूत्वा रसात्मका अहं वैश्वानरो भूत्वा प्राणिनाम्यहमाश्रिता प्राणपानसमाचुक्ता भुजमण्डं चतुर्विधम् रमाश्च चाहं हृदि सन्निविष्टो मतः सुदृज्ञानमोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदा उत्तमा पुरुषस्तन्या परमात्मे तथाहुत यो लोकत्रयमाविश्चद्भक्तावेश्वर यस्मात् क्रमदेतोऽहमखिलाद्विजोत्तमम् अतस्ते लोकवेदे च प्रथिता पुरुषोत्तमम् योमामेव वरकोडो जानाति पुरुषोत्तम सर्वाभिमतिमां सर्वावेदमार्ग इति गुह्यमंशास्त्रमिदमुक्तो यारः एतद्भुक्त्या प्रतिमां जगद्गर्तुकारः ॐ गच्छति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोग नाम पञ्चदशोऽध्यायः श्रीकृष्णार्पणमस्तुः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः सच्चिदानन्दरूपाय विश्वभक्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः हरिः ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु वृषादश्वा मारुतः वृषणे मातरः शुभं यावानो विदधे सूर्यगमायाः अग्ने जोहामनवः सोरचक्यसो विश्वेनो देवा अवसागमन्यः भद्रं कर्णेभिः शृणुयाम देव भद्रं पश्येमाक्षभियजतुराः स्थिरैरङ्गैस्तुष्टुवाक्षस्तनोभिर्व्यसेनो देवहितं यदायुः हरिः ॐ